जय सीताराम। रामाय रामभद्राय रामचंद्राय वेदसे रघुनाथाय नाथाय सीतायाः पतये नमः। सुंदरकांड चैप्टर 61, द मंकीज इन द हनी ग्रोव। ततो जांबवतो वाक्यम अग्रहिणन्त वन ओकसः अंगद प्रमुखा वीर हनुमान च महाकपिः प्रीतिमन्तः ततः सर्वे वायुपुत्र पुरः सराः महेन्द्र अग्रं परित्यज्य पुप्लुवुः प्लवग ऋषभाः मेरु मंदर संकाश मत्ता इव महागजाः चादयन्त इव आकाशं महाकाया महाबलाः सभाज्यमानं भूतैः तम आत्मवन्तं महाबलं हनुमन्त महावेगं वहन्त इव दृष्टिभिः राघवे च अर्थ निर्वृत्तं भर्तुः च परमं यशः समाधाय समृद्ध अर्थाः कर्म सिद्धिभिः उन्नताः प्रिय आख्यान उन्मुखाः सर्वे युद्ध अभिनन्दिनः सर्वे राम प्रतीकारे निश्चित अर्था मनस्विनः प्लवमानाः कम आप्लुत्य ततः ते कानन ओकसः नंदन उपमं आसेदुहु वनं द्रुम लतायुतं यत्तन मधुवनं नाम सुग्रीवस्य अभिरक्षितं अदृश्यं सर्वभूतानां सर्वभूत मनोहरं यत् रक्षति महावीर्यः सदा दधिमुख कपिः मातुलः कपि मुख्यस्य सुग्रीवस्य महात्मनः ते वनम उपागम्य बभूवुः परम उत्कटाः वानर इंद्रस्य मनः कांततमं महत् ततः ते वानर हृष्टा दृष्ट्वा मधुवनं महत् कुमारं अभ्ययाचन्त मधुनी मधुपिंगलाः ततः कुमारः तान् वृद्धान् जांबवत् प्रमुखान् कपिन् अनुमान्य ददौ तेषां निसर्गं मधुभक्षणे ततः त अनुमताः सर्वे संप्रहृष्टा वन ओकसः मुदिताः च ततः ते च प्रनृत्यन्ति ततः गायन्ति केचित् प्रणमन्ति केचिन् नृत्यन्ति केचित् प्रहसन्ति केचित् पतन्ति केचित् विचरन्ति केचित् प्लवन्ति केचित् प्रलपन्ति केचित् परस्परं केचित् उपाश्रयन्ते परस्परं केचित् अतिब्रुवन्ते परस्परं केचित् उपब्रुवन्ते परस्परं केचित् उपारमन्ते द्रुमाद्रुमं केचित् अभिप्लवन्ते क्षितौ नग अग्रान् निपतन्ति केचित् महीतलात् केचित् उदीर्ण वेगा महाद्रुम अग्राणि अभिसंपतन्ते गायन्तम् अन्यः प्रहसन् उपैति हसन्तम् अन्यः प्रहसन् उपैति रुदन्तम् अन्यः प्ररुदन् उपैति नुदन्तम् अन्यः प्रणुदन् उपैति समाकुलं तत्कपि सैन्यमासीन् मधुप्रपाण उत्कट सत्त्वचेष्टं न च अत्र कश्चिन्न बभूव मत्तो न च अत्र कश्चिन्न बभूव तृप्तो ततो वनं तत्परिभक्ष्यमानं द्रुमान् च विध्वांसित पत्रपुष्पान् समीक्ष्य कोपाद्दधिवक्त्र नाम विवारयामास कपिः कपिन् तान् स तैः प्रवृद्धैः परिभृत्यमानो वनस्य गोप्ता हरिवीरवृद्धः चकार भूयो मतिम् उग्रतेज वनस्य रक्षां प्रति वानरेभ्यः उवाच कांश्चित् परुषानि दृष्टम् असक्तमन्यान् च तलैः जगान समेत्य कैश्चित् कलहं चकार तथैव साम्ना उपजगाम कांश्चित् स तैः मदाच्च अप्रतिवार्य वेगै बलाच्च तेन अप्रतिवार्य मानैः प्रदर्शितः त्यक्त भयैः समेत्य प्रकृष्यते च अपि अनवेक्ष्य दोषम् नखैः तुदन्तो दशनैः दशन्तः तलैः च पादैः च समाप्नुवन्तः मदात् कपिं तं कपयः समग्रा महावनं निर्विषयं च चक्रुः
मंगलम कौशलेन्द्राय महनीय गुणाब्दे चक्रवर्ती चरण जय सर्वभौमाय मंगलम जय सीताराम।